हरिः ओम्। वन्दे शम्भोमापतिं सुरगुरुं वन्दे जगत्कारिणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। कलाभ्यां चूडालङ्कृतशशिकलाभ्यां निजतपः फलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्तो कत्रिभुवनशिवाभ्यां हृदि पुनः भवाभ्याम् आनन्दास्फुरतनुभवाभ्यां नतिरियं गळन्ति शम्भो त्वच्चरितसरितः किल्किशरजो दळन्ति दिकुल्या सरणिषु पतन्ति विजयताम् दिशन्ति संसार भ्रमण परितापोपशमनं वसन्ति मचेतो हृदभुवि शिवानन्दलहरी त्रैवेद्यं हृद्यं त्रिपुरहरमाद्यं त्रिनयनं जटाभार्योदारं चलदुर्गहारं मृगधरं महादेवं देवं मयि सदयभावं पशुपतिं चिदालम्बं साम्बं शिवमतिविडम्बं हृदि भजे सहस्रं वर्तन्ते जगति विभुः क्षुद्रफलदा न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलं हरिब्रह्मादीनामपि निकटभाजामसुलभं चिरं याचे शम्भो शिव तव पदाम्भोज भजनम्। स्मृतो शास्त्रे वैदे सकुन कवितागानपणितौ पुराणे मन्त्रे वा श्रुतिनटनहास्तेष्वचतुरः कथं राज्ञां प्रीतिर्भवति मयि कोऽहं पशुपते पशु मां सर्वज्ञा प्रदितकृपया पालय विभो घटो वा मृत्पिण्डो वाप्यणुरपि च धूमोऽग्निरचलः पटो वा तन्तुर्वा परिहरति किं घोरशमनं वृथा कण्ठक्षोभं वहसि तरसा तर्कवचसा पदाम्भोजं शम्भोर्भज परमसौख्यं व्रजसुधीः मनस्ते पादाब्जे निवसतु वचस्तोत्रपणितौ करचाव्यचायां श्रुतिरपि कथा कन्ननवितौ तव ध्याने बुद्धिनयनयुगलं मूर्तिमिपमे परग्रन्थे किं वा परमशिव जाने परमतः यथा भूति सुक्तौ रजतमिति काचास्मनमणि जले पैटे क्षीरं भवति मृगतृष्णासु सलिलम् तथा देव भ्रान्त्या भवति भवदन्यं जडजनो महादेवेशं त्वां मनसि जनमग्वा पशुपते गभीरे कासारे विशति विजने घोर विपिने विशाले शैले च भ्रमति कुसुमार्तं जडमतिः समर्पैक्यं चेतश्चरसिदमोमानाथ भवते सुखेनावसातुं जनैः न जानाति किमहो नरत्वं देवत्वं नगवन मृगत्वं मशकता पशुत्वं कीटत्वं भवतु विहगत्वाजिजननं सदा तत्पादाब्जस्मरण परमानन्दलहरी विहारासक्तं चेतुहृदयमिह किं तेन वपुषा कोटोर्भागे हेवायतिरपि जटी वा तरितरो नरो वा याकचैर्भवतु भव किं तेन भवति यतेयं हृत्पद्म्यं यदि भवतीनां पशुपते तदेयं स्वशम्भो भवसि भवभार्यं च वहसि गुहायां गेहे वा बहिरपि वने नोत्रिशिखरे जले वा वौनो वा वसतु वसते किं पदफलं सदा यस्मै वाजाकरणमपि शम्भो तव पदे स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी असाध्ये संसारे निजभजन दोरे जडतिया भ्रमन्तं मामन्तं परमकृपया पातुमुचितं मधन्या को दीना तव कृपण रक्षाति निपुणः त्वदन्यः को वा मे त्रिजगति शरण्यः वसुपते प्रभुस्त्वं दीनानां खलु परमबन्धु पशुपते प्रमुख्यों देशामपि किमुत बन्धुत्वमनयोः त्वयैव उटन्तव्या शिवमा तपराधा च सकलाः प्रयत्नात् कर्तव्यं मदवनन्मियं बन्धुसरणिः
उपेक्षा नो चेत् किं न हरसि भवद्यान विमुखां दुराशा भूयिष्ठा विधिलपि मशक्तो यदि भवान् स्थिरस्तत्वैदात्रं नन खलु सौहृतं पशुपते कदम्ब निर्यतं करनकमुखेनैव लुलितं विरिञ्चि दीर्घायुर्भवतु भवता तत्परशिरा चतुष्कं संरक्ष्यं सकलु भुवि दैन्यं लिखितवान् विचार को वा मां सौविशद कृपया पाति दिवते कटाक्ष व्यापार स्वयमपि च दीनावनपरः फलाद्वा पुण्यानं मयि करुणया न त्वयि विभो प्रसन्नेऽपि स्वामिन् भवदमलपादाब्धियुगलं कथं पश्येयं मां सगयति नमः सम्भ्रमजुषां निलिम्पानं द्रेणी निजकनकमाणिक्यमकुटैः त्वमेको लोकानं परमफलदो दिव्यपदवी वहन्तस्तन्मूलां पुनरपि भजन्ते हरिमुखाः कियद्वादाकिन्यं तव शिवमदासाचिकीयति कथां वद्रक्षां वहसि करुणापूरितदृशा दुरासा भूयिष्ठी दुरधिपगृहत्वारकटके दुरन्ति संसारे दुरितनिलये दुःखजनके मदायासां किं न्यव्यपनयसि कश्चोपकृतये वदेयं प्रीति चेत् तव खलु कृतादवयमपि सदा मोहाटव्यं चरति युवतीनां कुचगिरो नटत्याकाशाका स्वटति झुटिति स्वैरं वितः कपालिन् वीक्षो मे हृदय कपिमत्यन्तचपलं दृढं भक्त्या बद्ध्वा शिव भवदधीनं कुरु विभो धृतिस्तम्भाधार्यां दृढगुणनिबद्धां सगमनां विचित्रां पद्माख्यां प्रतिदिवससन्मार्गे घटितां स्मरारे मच्चेतां स्फुटपटकुटीं प्राप्य विसदां जयस्वामिन् सेत्या सह शिवगणैः सेवितविभो प्रलोभाद्यै दत्ताहरण परतन्द्रोदनि गृहे प्रवेशोद्युक्तस्तन् भ्रमति बहुधा तस्करपते यमं चेतच्चौर्यं कथमिह सहे शङ्कर विभो तवातीनं कृत्वा मयि निरपराधे कुरु कृपाम् करोमि त्वत्पूजां सपदि सुखदो मे शिवसि विभो विदित्वं विष्णुत्वं दिशति खलु तस्याः फलमिति पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् भक्षिमृगताम् मदृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो कदा वा कैलासे कनकमणिसौथे सह गणैः वसन् सिंहोरग्रे स्फुटघटित मूर्ताञ्जलिपुटः विभो साम्ब स्वामिन् परमशिव पाहीति निगदन् विधातॄणां कल्पान् क्षणमिव विनेष्यामि सुखतः तवैर्ब्रह्मादीनां जय जय वचो भिन्नियमिनां गणानां केळिभिर्मदकलमहोक्षस्य ककुदी सितं नीलग्रीवं त्रिनयन ममाश्लिष्टवपुषं कदा त्वां पश्येयं करद्रुतमृगं कण्डपरशुम् कदा वा त्वां दृष्ट्वा गिरिसदव भव्याङ्घ्रियुगलं गृहीत्वा हस्ताभ्यां शिरसि नयने वक्षसि वहान् समाश्लिष्याघ्रायां स्फुटजलजगन्धान् परिमला नलभ्यां ब्रह्मदैर्मुद मनुभविष्यामि हृदये करस्ते हेमाद्रौ गिरिजनकटस्ते धनपतौ गृहस्ते स्वच्चूजा मरसुरभि चिन्तामणिगणे शरस्ते सीतां सो चरणयुगलस्ते किल शुभे कमर्थं दासेयं भवतु भवदत्तरं मम मनः किमर्थं दासेयं भवतु भवदर्थं मम मनः सारूप्यं तव पूजने शिवमहादेवेति संकीर्तने सामीप्यं शिवभक्ति तुर्य जनता साङ्गत्य सम्भाषणे सालोक्यं सचराचरात्मिक तनुध्यानि भवानी विदे सायुज्यं मम सेजमत्र भवति स्वामिन् कृतार्थोऽस्म्यहम् त्वत्पादाम्बुजमर्चयामि परमं त्वां चिन्तयामि अन्वहं त्वामीशं शरण्यं व्रजामि वचसा त्वामेव याचे विभो वीजामेति स चाक्षुषं च करुणां दिव्यै चिरं प्रार्थितां शम्भो लोकगुरो मदीय मनसौ सौख्योपदेशं कुरु
वस्त्रोत्थूतमिदो सहस्रगदा पुष्पार्चने विष्णुता गन्धे गन्धवात्मतान्नपचने भर्विर्मुखाध्यक्षता पात्रे काञ्चनगर्भता शिवै चेत्पालेन्दु चूडामणे शुश्रूषां करवाणि ते पशुपते स्वामिन् त्रिलोकी गुरो नालम्ब परमोपकारकमिदं त्वेकं पशूनां पते पश्यन् कुक्षिकतां चराचरगणान् बाह्यस्थितान् रक्षितुं सार्वामत्य पलायनौषधमतिज्वालाकरं भीकरं नेचीयुतं गरिलं गलेन गिलितो नोद्वीनमेव त्वया व्यालोग्रश्चकलामरातिवयेदः क्वेळयकथं नात्वया दृष्टा किञ्च करे धृतकरतले किं पक्वजम्बूफलम् देवायां नीतश्च सिद्धकुटिका आकण्ठदेशे भृतः किं ते नीलमणिर्विभूषणमयं शम्भो महात्मन् वद नालं वा सकृतीव देव भवतस्सेवानतिर्वानुतिः पूजा वा स्मरणं कथाश्रवणमप्यालोकनं मादृशां स्वामिन्नस्थिरदेवतानुसरणायासेन किं लभ्यते का वा मुक्तिरितः कुतो भवति चेत् किं प्रार्थनीयं तदा किं भ्रूमस्तव साहसं वजुपदे कस्याति शम्भो भवा धैर्यं चेदृशमात्मनस्थिति रियं च नये कथं लभ्यते दृश्यतीव गणं त्रस्पुरिगणं न सत्प्रपञ्चं लयं पश्यन्निर्पय एक एव विहरत्यानन्दसान्द्रो भवान् योगक्षेम दुरन्धर सकलश्रेयप्रदोद्योगिनो दृष्टा दृष्टमतोपदेशकृतिनो बाह्यान्तरव्यपिनः सर्वज्ञ सदयाकरस्य वहदा किं वेदितव्यं मया शम्भो त्वं परमान्तरङ्गैति मे चेते स्मराम्यन्वहम् भक्तो भक्ति गुणामृति मुदमृता पूर्णे प्रसन्ने मनः कुम्भी साम्बतवाङ्घ्रिपल्लवयुगं संसाप्य संफित्फलम् सत्वं मन्त्रमुदीरयन् निज शरीरागारशुद्धिं वहन् पुण्यां प्रकटीकरोमि रुचिरं कल्याणमापातयन् आम्नायां बुद्धिमादरेण सुमनश्चङ्गासमुद्यन्मनो मन्थानं दृढभक्तिरज्जु सहितं कृत्वा मतित्वा ततः सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमतां नित्यानन्दसुधां निरन्तरमा सौभाग्यमातन्वते प्राक्पुण्याचलमार्गदर्शित सुधामूर्ति प्रसन्न शिवां सोमश्चक्नसेवितो मृगधर पूर्णस्तमो मोचकः चेतः पुष्करलक्षितो भवति चेदानन्दपाथो निधिः प्रागल्पेन विजृम्भते स्वमनसा वृत्तिस्तथा जायते धर्मो मे चतुरं सुचरिता पापं विनाशं गतं कामक्रोधमदादयो विगलितः कालश्चुकाविष्कृतः ज्ञानानन्त्यमहौषधिश्चुफलिता कैवल्यन्नाथे सदा मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते धीयन्त्रेण वचो घटेन कविता कुलयोपकुल्याक्रमै रानीतै जगदासवसचरितां भोरासि दिव्यामृतैः वृत्तिधारयुता च वैत्तिकलमा साफल्यमातन्वत्रे दुर्भिक्षान् मम सेवकस्य भगवन् विश्वेशभिः कुतः पापोत्प्यात विमोचनाय रुचिरैश्वर्याय मृत्युञ्जय स्तोत्रध्याननति प्रदक्षिण सपर्यालोकनाकन्नवे जीवाचित्रशिरोङ्गी हस्तनयन श्रोत्रैरहं प्रार्थितो मामा ज्ञापयत निरूपय मुहुर्मामेव मामेव च गाम्भीर्यं परिकापदं घनदृति प्राकार उयत्कुण स्तोमश्चाप्तबलं घनेन्द्रिय च यो द्वाराणि देहस्थितः विद्यावस्तु समृद्धिरिच्च किल सामग्री समेते सदा दुर्गाति प्रिय देव मामक मनो दुर्गे निवासं कुरु मा गच्छस्त्वमितस्ततो गिरिशभो मय्येव वासं कुरु स्वामिन्नादिकिरात मामकमनकान्तारसीमान्तरे वर्तन्ते बहुशा मृगा मददुषो माचर्यं मोहादय स्थानत्वा मृगया विनोदरुचिता लाभं च सम्प्राप्स्यसि करलग्न मृग करीन्द्रभङ्गो घनजयदोलविकण्डनो सजन्तुः गिरिशो विशदाकृति च चेतः कुहरे पञ्चमुखोऽसि कुतोऽपि
ఛందస్సాకిశిఖాన్వితే ద్విజవరే సంసేవితే శాశ్వితే సౌఖ్యాపాదినికేతవేదిని సుధాసారై ఫలై దీపితే చేతపట్టి శిఖామణి త్యజరుదా సంచారమన్యైరలం నీచం శంకర పాదపద్మయుగళే నీడే విహారం కురు అకీర్ణేన కరాజికాంతి విభవైరుజస్తుధా విభవై రాధౌ తేపి చ పద్మరాగలలితే హంస ప్రజైరాశ్రితే నిత్యం వ్యక్తి వధూగణైచిరహసి స్వేచా విహారం కురు స్థిత్వా మానస రాజహంస గిరిజానాదాంగ్రి సౌధాంతరే శంభుత్యాన వసంత సంగిని వృదారామే ఖజిన్నచ్చదా స్రస్తా భక్తిలతాక్షటా విలసిత పుణ్య ప్రవాళాశ్రితా దీప్యంతే గుణకోరకా జపవచ పుష్పాచ సత్వాసిన్యాః జ్ఞానానంద సుధామరిందలహరే సంఫిత్ఫలాభ్యున్నతి నీచానంద రసాలయం స్వరమణి స్వాంతాంబుశ్చాతాశ్రయం స్వచ్ఛం స్వద్విజ సేవితం కలుషహృత్ పద్మాసనావిష్కృతం శంభుత్యన్న సరోవరం వ్రజ మనోహంసావతం సుస్థిరం కిం క్షుద్రాశ్రయ పల్వల భ్రమణ సంజాత శ్రమం ప్రాప్స్యసి ఆనందామృత పూరిత హరిపదాంబోజాల వాలోత్యత స్థైర్యోపగ్నమువేత్య భక్తిలతికా కోపసకాన్విత ఉచ్చైన్మానసకాయ మానసపటలీ మాక్రమ్య నిష్కల్మషా నైచాభీత ఫలప్రదా భవతు మే సత్కర్మ సంవర్ధిత సంధ్యారంభ విజృంభితం శృతిశిరస్థానాంతరాధిష్ఠితం సప్రేమ భ్రమరాభిరామమసకృత్సద్వాసన శోభితం భోగీంద్రాభరణం సమస్త సుమన పూజ్యం గుణావిష్కృతం సేవే శ్రీగిరి మల్లికార్జున మహాలింగం శివాలింగితం సేవే శ్రీగిరి మల్లికార్జున మహాలింగం శివాలింగితం